गुरु शिरोभूत् श्रीनारद सत्र समागत स्वरूपमवतरन् महर्षिः आद्यादि सम्पूजित आसनस्थो व्यासेन पृष्ठ प्रहसन्निवाः किं चिन्तया कृष्ण भजस्व देवी कृपावती वाञ्छित दानदक्ष आहेतुरेष खलु सर्वहेतुः निरस्त साम्यातिशयान्वितः सैषा महाशक्तिरिति प्रसिद्धा यदाज्ञया ब्रह्मणेश रुद्र ब्रह्माण्ड सर्ग स्थिति संवृत्तिश्च कुर्वन्ति कालेन च ते स्वतन्त्राः यस्याश्च ते शक्तिभिरेव सर्वकर्माणि कुर्वन्ति सुरासुराद्याः मर्त्या मृगा कृष्णपदत्रिणश्च शक्ते विधेयाः प्रत्यक्षमुख्येन च साप्रमाणैः नेयातपोभिः कठिनैव वैश्य न वेदशास्त्राध्ययनेन चापि भक्तैव जानाति पुमान् महेशी तामेव भक्त्या सततं भजस्व सर्वार्थदं कृष्ण तवास्तु भद्रम् इत्युच्युषे ब्रह्मसुते गते स व्यासस्य बोधं गिरिमारुरोह इहास्मि पर्याकुलचित्तवृत्तिः गुरुं न पश्यामि महत्तमं च सन्मार्गतो मां नय विश्वमातः प्रसीद मे त्वां शरणं व्रजामि अनाथस्य दीनस्य कृष्णातुरस्य भयातस्य भीतस्य बद्धस्य जन्तो त्वमेका देवी विशालकर्त्री नमस्ते जगत्तारिणी